श्रीगणेशाय नमः। श्रीमहागणपति सहस्रनाम स्तोत्रम्। व्यास उवाच कथं नाम्नां सहस्रं स्वं गणेश उपदिष्टवान्। शिवायै तन्ममाचक्ष्व लोकानुग्रहतत्पर। ब्रह्मोवाच देव एवं पुरा रातिः पुरत्रयजयोद्यमे। अनर्चनाद्गणेशस्य जातो विघ्नाकुलः किल। मनसा सा विनिर्धार्य ततस्तद्विघ्नकारणं महागणपतिं भक्त्या समभ्यर्च्य यथाविधि। विघ्नप्रशमनोपायमपृच्छद पराजितः। सन्तुष्टः पूजया शम्भोर्महागणपतिः स्वयं। सर्वविघ्नैकहरणं सर्वकामफलप्रदं। ततस्तस्मै स्वकं नाम्नां सहस्रमिदमब्रवीत्। ॐ अस्य श्रीमहागणपतिसहस्रनाम स्तोत्रमन्त्रस्य महागणपतिर्ऋषिः अनुष्टुप् छन्दः। महागणपतिर्देवता गम्बीजं हुं शक्तिः स्वाहा कीलकं। चतुर्विधपुरुषार्थसिद्ध्यर्थे जपादौ विनियोगः। अथ न्यास। ॐ गां अङ्गुष्ठाभ्यां नमः। हृदयाय नमः। ॐ गीं तर्जनीभ्यां नमः। शिरसे स्वाहा। ॐ गूं मध्यमाभ्यां नमः। शिखायै वषट्। ॐ गैं अनामिकाभ्यां नमः। कवचाय हुं। ॐ गौं कनिष्ठिकाभ्यां नमः। नेत्रत्रयाय वौषट्। ॐ गः करतलकरपृष्ठाभ्यां नमः। अस्त्राय फट्। अथ ध्यानं। पञ्चवक्त्रो दशभुजो बालचन्द्रः शशिप्रभः। मुण्डमालः सर्पभूषो मुकुटाङ्गदभूषणः। अग्न्यर्कशशिनो भाभिस्तिरस्कुर्वन् दशायुधः। मानसोपचारैः सम्पूज्य ॐ लं पृथिव्यात्मकं गन्धं परिकल्पयामि। ॐ हम् आकाशात्मकं पुष्पं परिकल्पयामि। ॐ यं वायवात्मकं धूपं परिकल्पयामि। ॐ रं वह्न्यात्मकं दीपं दर्शयामि। ॐ वम् अमृतात्मकं नैवेद्यं निवेदयामि। ॐ सौं सर्वात्मकं सर्वोपचारान् समर्पयामि। श्रीमहागणपतिसहस्रनाम स्तोत्रम्। श्रीमहागणपतिरुवाच ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः। एकदष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः। लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः। सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः। भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः। हेरम्बः सम्बरः शम्भुर्लम्बकर्णो महाबलः। नन्दनो लम्पटो भीरुर्मेघनादो गणञ्जयः। विनायको विरूपाक्षो धीरशूरो वरप्रदः। महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः। रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनासनः। कुमारगुरुरीशानः पुत्रो मूषकवाहनः। सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः। अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः। कटङ्कटो राजपुत्रः शालकः संमितोमितः। कूष्माण्डसाम्बशम्भूतिर्दुर्जयो धूर्जयो जयः। भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः। विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्घृणिः। कविः कविनानिर्षभो ब्रह्मणां ब्रह्मणस्पतिः। ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः। हिरण्मयपुरान्तःस्थः सूर्यमण्डलमध्यगः। कराहतिध्वस्तसिन्धुसलिलः पूषदन्तभेत्। उमाङ्ककेलिकुतुकी मुक्तिदः कुलपालनः। किरीटी कुण्डलीहारी वनमाली मनोमयः। वैमुख्यहतदैत्यश्रीः पादाहतिजितक्षितिः। सद्यो जातस्वर्णमुञ्जमेखली दुर्निमित्तहृत्। दुःस्वप्नहृतप्रहसनो गुणीनादप्रतिष्ठितः। स्वरूपः सर्वनेत्राधिवासो वीरासनाश्रयः। पीताम्बरः खण्डरदः खण्डेन्दुकृतशेखरः। चित्राङ्कश्यामदशनो बालचन्द्रश्चतुर्भुजः। योगाधिपस्तारकस्थः पुरुषो गजकर्णकः।
गणाधिराजो विजयस्थिरो गजपतिध्वजी देवदेवः स्मरप्राणदीपको वायुकीलकः विपश्चिद्वरदो नादोन्नादभिन्नबलाहकः वराहर्दनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभूः शम्भुतेजाः शिवाशोकाहारी गौरीसुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः यज्ञकायो महानादो गिरिर्वस्मासुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः ब्रह्माण्डकुम्भश्चिद्व्योमा भालः सत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषोऽग्न्यर्कसोमदृक् गिरीन्द्रैकर्दो धर्माधर्मोष्ठः सामबृंहतः ग्रहर्षदशनो वाणी जिह्वो वासवनासिकः कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलीकस्तारकानखः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोत्कटः व्योमनाभिः श्रीहृदयो मेरुपृष्ठोर्णवोदरः कुक्षिस्थयक्षगन्धर्वा रक्षा किन्नरमानुषः पृथिवीकटिः श्रेष्ठलिङ्गः शैलो रुद्रस्रजानुकः पातालजङ्घो मुनिपात्कालाङ्गुष्ठत्रयीतनुः ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः रत्पद्मकर्णिकाशाली वियत्केलिसरोवरः सद्भक्तध्याननिगडः पूजावारीनिवारितः प्रतापी कश्यपसुतो गणपोऽभिष्टपी बली यशस्वी धार्मिकः सोजाः प्रथमः प्रथमेश्वरः चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोधृतपदोज्ज्वालनी मौलिलालितः नन्दानन्दितपीठश्रीर्भोगदाभूषितासनः सकामदायिनीपीठ स्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्या नित्यावतंसितः सविघ्ननाशिनीपीठ सर्वशक्त्यम्बुजाश्रयः लिपिपद्मासनाधारो वह्निधामत्रयाश्रयः उन्नतप्रपदो गूढगुल्फः संवृतपार्ष्णिकः पीनजङ्घः श्लिष्टजानुः स्थूलोरुः प्रोन्नमत्कटिः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामरदस्तुङ्गः सभ्यदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटकः सर्पग्रेवय्यकाङ्गदः सर्पकक्षोदराबन्धः सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्ते क्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः श्वेतः श्वेताम्बधरः श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरबीजितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणं सर्वदैककरः सारङ्गी बीजापूरी गदाधरः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलः शाली मञ्जरीभृत्स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः पूर्णपात्रीकम्बुधरो बिधृतालिसमुद्गकः मातुलिङ्गधरश्च्यूतकलिकाभृतकुठारवान् पुष्करस्थस्वर्णघटी पूर्णरत्नबिभर्षकः भारती सुन्दरीनाथो विनायकरतिप्रियः महालक्ष्मीप्रियतमः सिद्धलक्ष्मीमनोरमः रमारमेशपूर्वाङ्गो दक्षिणो मामहेश्वरः महीवाराह वामाङ्गो रतिकन्दर्पपश्चिमः आमोदामोदजननः सप्रमोदप्रमोदनः समेधितसमृद्धश्रीर्रिद्धिसिद्धिप्रवर्तकः दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः मदनावत्याश्रिताङ्घ्रिकृतदौर्मुख्यदुर्मुखः विघ्नसम्पलवोपघ्नः सेवो निद्रमदद्रवः विघ्नकृन्निघ्नचरणो द्रावणी शक्तिसत्कृतः तीव्रा प्रसन्ननयनो ज्वालनी पालितैकदृक् मोहिनी मोहनो भोगदायनी कान्तिमण्डितः कामनीकान्तवक्ता श्रीरधिष्ठितवसुन्धरः वसुन्धरामदोनद्धः महाशङ्खनिधिप्रभुः नमद्वसुमतीमौली महापद्मनिधिप्रभुः सर्वसद्गुरुसंसेव्यः शोचिस्केशहृदाश्रयः ईशानमूर्धा देवेन्द्रशिखापवननन्दनः
अग्रप्रत्यग्रनयनो दिव्यास्त्राणां प्रयोगवित् ऐरावतादि सर्वासा वारणावरणप्रियः वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जय परिवारो विजया विजयावहः अजितार्चितपादाब्जो नित्या नित्यावतंसितः विलासनीकृतोल्लासः सौण्डी सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलः इच्छाशक्ति ज्ञानशक्ति क्रियाशक्तिनिसेवितः सुभगा संसृतपदो ललिता ललिताश्रयः कामनी कामनः काममालनीके लीलालितः सरस्वत्याश्रयो गौरीनन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः नलनीकामुको वामा रामो ज्येष्ठा मनोरमः रौद्रीमुद्रितपादाब्जो हुम्बीजस्तुङ्गशक्तिकः विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः अमृताब्धिकृतावासो मद्घूर्णितलोचनः उच्छिष्टगण उच्छिष्टगणेशो गणनायकः सार्वकालिकसंसिद्धिर्नित्यशैवो दिगम्बरः अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः अनाविलो प्रतिरथो ह्यच्युतो मृतमक्षरम् अप्रतर्क्योच्छयो जय्यो नाधारो नामयो मलः अमोघसिद्धिरद्वैतमघोरो प्रमिताननः अनाकारोऽब्धिभूम्यग्निबलघ्नो व्यक्तलक्षणः आधारपीठ आधार आधाराधेयवर्जितः आखुकेतन आशापूरक आखुमहारथः इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः इक्षुचापातिरेकश्रीरिक्षुचापनिसेवितः इन्द्रगोपसमानश्रीरिन्द्रनीलसमुद्युतिः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः इदमप्रिय इडाभाग इराधामेन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौलिरीशान ईशानसुत इतिः ईषणात्रयकल्पान्त ईहा मात्रविवर्जितः उपेन्द्र उड्डुभ्रन्मौलिरुण्डेरकबलिप्रियः उन्नतानन उत्तुंग उदारत्रिदशाग्रणीः ऊर्जस्वानूष्मलमद ऊहापोहदुरासदः ऋग्यजुःसामसम्भूतिर्रिद्धिसिद्धिप्रदायकः ऋजुचित्तैकसुलभऋणत्रयविमोचकः लुप्तविघ्नः स्वभक्तानां लुप्तशक्तिसुरद्विषां लुप्तश्रीर्विमुखार्चानां लूताविस्फोटनाशनः एकारपीठमध्यस्थ एकपादकृतासनः एजिताखिलदैत्यश्रीरेधिताखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्यमहिकामुषिमकप्रदः ऐरम्मदसमोन्मेष ऐरावतनिभाननः ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः औदार्यनिधिरौधत्य धुर्य औन्नत्यनिस्वनः अंकुशः सुरनागानाम् अंकुशः सुरविद्विषाम् समस्तविसर्गान्तपदेषु परिकीर्तितः कमण्डलुधरः कल्पः कपर्दी कलभाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कदम्बगोलकाकारः कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कथकः कटिसूत्रभृत् खर्वः खड्गप्रियः खड्गखान्तान्तस्थः खनिर्मलः कल्वाटशृङ्गनिलयः खट्वाङ्गी खदुरासदः गुणाढ्यो गहनोगस्थो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीवार्णपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुहाब्धिस्थो गुरुगम्यो गुरोर्गुरुः घण्टाघरिघरिकामाली घटकुम्भो घटोधरः चण्डश्चण्डेश्वरसुरश्चण्डी सचण्डविक्रमः चराचरपतिश्चिन्तामणिचर्वणलालसः छन्दश्छन्दो वपुश्छन्दो दुर्लक्ष्यच्छन्दविग्रहः जगद्योर्निर्जगत्साक्षी जगदीशो जगन्मयः जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः झलज्झलोलसद्दान झङ्कारी भ्रमराकुलः टङ्कारस्फारसरामष्टङ्कारी मणिनूपुरः ठद्वै पल्लवान्तः स्थसर्वमन्त्रैकसिद्धिदः डिण्डिमुण्डो डाकनीशो डामरो डिण्डिमप्रियः ढक्कानिनादमुदितो ढौको ढुण्डिविनायकः तत्त्वानां परमं तत्त्वं तत्त्वं पदनिरूपितः तारकान्तरसंस्थानस्तारकस्तारकान्तकः स्थाणुस्थाणुप्रियः स्थाता स्थावरं जङ्गमं जगत् दक्षयज्ञप्रमथनो दाता दानवमोहनः दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः दन्तप्रभिन्ना भ्रमालो दैत्यवारणदारणः दष्ट्रालग्नदीपघटो देवार्थनिग्रजाकृतिः धनधान्यपतिर्धन्यो धनदो धरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः
नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदं परात्परः पशुपतिः पशुपाशविमोचकः पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः पद्मप्रसन्ननयनः प्रणता ज्ञानमोचनः प्रमाणप्रत्ययातीतः प्रणतार्तिनिवारणः फलहस्तः फणिपतिः फेत्कारः फाणितप्रियः बाणार्चिताङ्घ्रियुगलो बालकेलिकुतूहली ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्डो ब्रह्मवित्प्रियः ब्रह्मनादाग्र्यचीत्कारो ब्रह्माण्डबलिमेखलः रोक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मंत्रो मंत्रपतिर्मन्त्री मदमत्तमनोरमः मेखलावान् मन्दगतिर्मतिमत्कमलेक्षणः महाबलो महावीर्यो महाप्राणो महामनाः यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याजिको याजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणार्चितः रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्ष्यं लक्ष्यप्रदो लक्ष्यो लक्ष्यस्थो लड्डुकप्रियः लानप्रियो लास्यपरो लाभकृल्लोकविश्रुतः वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः वामदेवो विश्वनेता वज्रिवज्रनिवारणः विश्वबन्धनविष्कम्भाधारो विश्वेश्वरप्रभुः शब्दब्रह्मसमप्राप्यः शम्भुशक्तिगणेश्वरः शास्ताशिखाग्रनिलयः शरण्यः शिखरीश्वरः षडऋतुकुसुमस्रग्वी षडाधारः षडक्षरः संसारवैद्यः सर्वज्ञः सर्वभेषजभेषजं सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः सिन्दूरितमहाकुम्भः सदसद्व्यक्तिदायकः साक्षी समुद्रमथनः स्वयंसंवेद्यः स्वदक्षिणः स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी हंसो हस्तिपिशाची सोहवनं हव्यकव्यभुक् हव्योहुतप्रियो हर्षो हृल्लेखा मन्त्रमध्यगः क्षेत्राधिपः क्षमाभर्ता क्षमा परपरायणं क्षिप्रक्षेमकरः क्षेमानन्दः क्षोणीसुरद्रुमः धर्मप्रदोऽर्थतः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवतो भुक्तिमुक्तिफलप्रदः आभिरूप्यकरो वीर श्रीपदो विजयप्रदः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः मेघादः कीर्तिदः शोकाहारी दौर्भाग्यनाशनः प्रतिवादी मुखस्तंभो रुष्टचित्तप्रसादनः पराभिचारशमनो दुःखभञ्जनकारकः लवस्त्रुटिः कलाकाष्ठानिमेषत्तत्परः क्षणः घटीमुहूर्तं प्रहरो दिवानक्तमहर्निशं पक्षो मासोऽयनं वर्षं युगं कल्पो महालयः राशिस्तारातिथिर्योगो वारः करणमसङ्कम लग्नं होराकालचक्रं मेरुः सप्तर्षयो ध्रुवः राहुर्मन्दः कविर्जीवो बुधो भौमः शशिरविः कालः सृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं च यत् भूरापोऽग्निर्मरुद्व्योमाहङ्कृतिः प्रकृतिः पुमान् ब्रह्मा विष्णु शिवो रुद्र ईशा शक्तिः सदाशिवः त्रिदशाः पितरः सिद्धा यक्षा रक्षांसि किन्नराः साध्या विद्याधरा भूता मनुष्याः पशवः खगाः समुद्राः सरितः शैलाभूतं भव्यं भवोद्भवः सांख्यं पातञ्जलं योगः पुराणानि श्रुतिः स्मृतिः वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकं वैखानसं भागवतं सात्वतं पाञ्चरात्रकं शैवं पाशुपतं कालामुखं भैरवशासनं शाक्तं वैनायकं सौरं जैनमाहर्तसंहिता सदसद्व्यक्तमव्यक्तं सचेतनमचेतनं बन्धो मोक्षः सुखं भोगो योगः सत्यमणुर्महान् स्वस्ति हुं फट् स्वधा स्वाहा स्रौषड् वौषड् वसण्डमः ज्ञानं विज्ञानमानन्दो बोधः संवीक्षमो यमः एक एकाक्षराधार एकाक्षरपरायणः एकाग्रधीरेकवीर एकानेकस्वरूपधृक् द्विरूपो द्विभुजो द्यक्षो द्विवर्दो द्विपरक्षकः द्वयमातुरो द्विवदनो द्वन्द्वातीतो द्वयातिगः त्रिधामातिकिरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिस्त्रिलोचनः चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः
चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यः पञ्चकृत्यकृत् पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चतालः पञ्चकरः पञ्चप्रणवभावितः पञ्चब्रह्ममयस्फूर्तिः पञ्चावर्णवारितः पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिवात्मकः षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिभेदकः षडध्वध्वान्तविध्वंसी षडङ्गुलमहाहृदः षण्मुखः षण्मुग्भ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षडूर्मिर्भयभञ्जनः षट्तर्कदूरः षट्कर्मा निरतः षड्रसाश्रयः सप्तपातालचरणः सप्तदीपोरुमण्डलः सप्तस्वरलोकमुकुटः सप्तसप्तिवरप्रदः सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः सप्तछन्दोनिधिः सप्ताहोता सप्तस्वराश्रयः सप्ताब्धिकेलिकासारः सप्तमातृनिसेवितः सप्तछन्दोमोदमदः सप्तछन्दोमखप्रभुः अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभूरष्टपत्राम्बुजासनः अष्टशक्तिसमृद्धश्रीरष्टैश्वर्यप्रदायकः अष्टपीठोपपीठश्रीरष्टमातृसमावृतः अष्टभैरवसेव्योष्टवसुवन्द्योष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः नवनागासनाध्यासी नवनिध्यनुशासिता नवद्वारपुराधारो नवाधारनिकेतनः नवनारायणस्तुत्यो नवदुर्गानिसेवितः नवनाथमहानाथो नवनागविभूषणः नवरत्नविचित्राङ्गो नवशक्तिशिरोद्धृतः दशात्मको दशभुजो दशदिग्बतिबन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशासाव्यविपग्रहः एकादशादिभिरुद्रैः स्तुत एकादशाक्षरः द्वादशो दण्डदोरदण्डो द्वादशान्तनिकेतनः त्रयोदशविधा भिन्ना विश्वदेवाधिदैवतम् चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभुः चतुर्दशादिविद्याढ्यश्चतुर्दशजगतप्रभुः सामपञ्चदशः पञ्चदशी सीतासु निर्मलः षोडशाधारनिलयः षोडशस्वरमात्रिकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः कलासप्तदशी सप्तदशः सप्तदशाक्षरः अष्टादशद्वीपपतिरष्टादशपुराणकृत् अष्टादशौषधिसृष्टिरष्टादशविधिस्मृतः अष्टादशलिपिव्यष्टिसमष्टिज्ञानकोविदः एकविंशः पुमानेकाविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेशः सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवाधीशश्चतुस्त्रिंशन्महाहृदः षट्त्रिंशत्तत्त्वसम्भूतिरष्टात्रिंशत्कलातनुः नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः पञ्चाशद्विष्णुशक्तिसः पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुःश्रेणी त्रिषष्ट्यक्षरसंश्रयः चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः चतुष्षष्टिमहासिद्धियोगिनी वृन्दवन्दितः अष्टषष्टिमहातीर्थक्षेत्रभैरवभावनः चतुर्नवतिमन्त्रात्मा षण्डवत्यधिकप्रभुः शतानन्दः शतधृतिः शतपत्रायते क्षणः शतानीकः शतमखः शतधारावरायुधः सहस्रपत्रनिलयः सहस्रफणभूषणः सहस्रशिरसा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनामसंस्तुत्यः सहस्राक्षबलापहः दशसहस्रफणभृत्फणिराजकृतासनः अष्टाशीतिसहस्राद्य महर्षिस्तोत्रयन्त्रितः लक्षाधीशप्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रेतश्चतुर्लक्षप्रकाशितः चतुरशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रतीकासः कोटिचन्द्रांशुनिर्मलः शिवाभवाध्युष्टकोटिविनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः ॐ जय जय श्रीगणेशार्पणमस्तु। ॐ इति वैनायकं नाम्नां सहस्रमिदमीरितम्।